भवद्भ्यः सर्वेभ्यः नमस्कारः। मम नाम छगल अस्ति। अद्य अहं कदलीशकं कर्तुम् कर्तुम् अस्माकं कदलीफलम्, एकं दूधस्य ग्लासः, कश्चित् शर्करा च आवश्यकः। प्रथमं कदलीफलं छित्त्वा च कर्तव्यम्। तथा मिश्रके स्थापयति। तस्य उपरि एकं दूधस्य ग्लासः पातयन्ति। तदनन्तरम् एकं चमचं शर्करामपि योजयन्तु। वयं मिश्रके सम्यक् मिश्रयामि। वयं छेनीद्वारा उद्धृत्य काचस्य ग्लासः पातयिष्यामः। अधुना कङ्कः सज्जः अस्ति। धन्यवादः।